जानकीकान्तस्मरणं जय जय राम राम। अथ सप्तदशः सर्गः। श्रीहरये नमः। ततः कुमुदषण्डाभः निर्मलो निर्मलं स्वयं प्रजगाम नभश्चन्द्रः हंसो नीलमिवोदकं। श्रीहरये नमः। ततः कुमुदषण्डाभः निर्मलो निर्मलं स्वयं प्रजगाम नभश्चन्द्रः हंसो नीलमिवोदकं। साचिव्यमिव कुर्वन् सः प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजं। सददर्श ततः सीतां पूर्णचन्द्रनिभाननां शोकभारैरिव न्यस्तां भारेर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् पवनात्मजः। सददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षी मेघकर्णाञ्च कर्णप्रावरणां तथा अकर्णां शङ्कुकर्णाञ्च मस्तकोच्छ्वासनासिकाम् अतिगायोत्तमाङ्गीञ्च तनुशीर्घशिरोधरां ध्वस्तकेशीं तथा केशीं केशकम्बलधारिणीं लम्बकर्णललाटाञ्च लम्बोदरपयोधरां लम्बोष्टीं चुबुकोष्टीञ्च लम्बास्यां लम्बजानुकां ह्रस्वां दीर्घां तथा कुब्जां विकटां वामनां तथा कराळां भुग्नवक्त्राञ्च पिङ्गाक्षीं विकृताननां विकृताः पिङ्गळाः कालीः क्रोधनाः कलहप्रियाः कालायसमहाशूल कूटमुद्गरधारिणीः वराहमृगशार्दूल महिषाजशिवामुखीः गजोष्ट्रहयपादीश्च निखातशिरसोपराः एकहस्तैकपादाश्च करकर्ण्यश्वकर्णिकाः गोकर्णीः हस्तिकर्णीश्च हरिकर्णीस्तथापराः अनासा अतिनासाश्च त्र्यङ्नासा विनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः अस्तिपादा महापादाः गोपादाः पादचूलिकाः अतिमात्रशिरोग्रीवाः अतिमात्रकुचोदरीः अतिमात्रस्य नेत्राश्च दीर्घजिह्वानखास्तथा अजामुखीर्हस्तिमुखीः गोमुखीः सूकरीमुखीः हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः कराळाधूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्तीः सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गी मांसशोणितभोजनाः ताददर्शकपिश्रेष्ठः रोमहर्षणदर्शनाः स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिं तस्यादश्चाश्च तां देवीं राजपुत्रीमनिन्दितां लक्षयामास लक्ष्मीवाणे हनुमाने जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्यां च्युतां भूमौ तारां निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैः रुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसाधिपसंवृद्धां बन्धुभिश्च विनाकृतां वियूथां सिंहसंवृद्धां पद्मां गजवधूमिव चन्द्ररेखां पयोदान्ते
शारदाभ्रैरिवावृतां कृष्टरूपमसंस्पर्शात् अयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसीवशे अशोकवनिगा मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं लताम् अकुसुमामिव सामलेन च दिग्धान्ति वपुषा चाप्यलङ्कृता मृणालीपङ्गदिग्धेव विभाति न विभाति च मलिनेन च वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशापाक्षीं ददर्श हनुमान् कविः तां देवीं दीनवदनाम् अदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशापनिभेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैः वृक्षाणि पल्लवदारिणः सङ्घातिमिव शोकानां दुःखस्योर्मिमिवोत्थितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीं हर्षजाणि सशुश्रोणि तां दृष्ट्वा मदिरेक्षणां मोज हनुमांस्तत्र नमश्चक्रे च राघवं नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टः हनुमाने संवृतोऽभवत् श्रीहरये नमः। नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टः हनुमान् संवृतोऽभवत् श्रीहरये नमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तदश सर्गः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामिनः जय